जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं। तदनन्तरं सर्वाणि कार्याणि जनकः कृतवान्। रात्रावेव बहु कार्याणि कृत्वा निद्रां कृतवन्तः। सर्वेपि जनकनगरे सुताभ्याम् ऊर्मिलाया एवं सीतया च सह कर्तव्यानि कार्याणि अपि कारितवन्तः। तदनन्तरं ताभ्यां सहैव रात्रौ निद्रां कृतवान् सः जनकमहाराजः। पुनः मम पुत्री अन्यत्रैव गमिष्यति, तया सह आभ्यां सह अहं पुनः आत्मीयतया स्थातुं न शक्नोमि इति सः तथा कृतवान्। ततः प्रभाते जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं। प्रभाते सति जनकः सर्वकार्याणि समाप्य महर्षिभिः सह उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं शतानन्दम् उक्तवान्। भ्राता मम महातेजाः वीर्यवान् अतिधार्मिकः कुशध्वज इति ख्यातः पुरीम् अध्यवसच्छुभाम्। मम भ्राता महातेजाः अस्ति, वीर्यवान्, भवान् जानाति खलु, अत्यन्तं धार्मिकः, कुशध्वज इति तस्य नाम। पुरीमध्यवसच्छुभम्। सांकाश्या इति पुरी वर्तते, तस्यां निवासं करोति। अध्यवसत् निवासं पूर्वमेव आरब्धवान्। वार्याफलकपर्यन्तां पिबन्निक्षुमतीं नदीं। वारि आफलकपर्यन्ताम्। फलकमिति एकं स्थानं। फलकपर्यन्तां इक्षुमतीं नदीं वारि पिबन्। फलकमिति एकं स्थानम्, अतः फलकपर्यन्तं स्थितां इक्षुमतीं नदीं वारि तज्जलं पिबन् सांकाश्यां पुण्यसंकाशां विमानमिव पुष्पकं विमानमिव वर्तते तत्र सांकाश्या नगरी। तां नगरीम् अध्यवसत् शुभाम्। नाम तत् नगरी कथमस्ति इत्युक्ते पर्वतेषु वर्तते नदी। फलकपर्यन्तम् इत्युक्ते फलकम् इत्युक्ते तत्र उपरि वेदिका, पर्वतस्य उपरि या वेदिका भवति सा फलक। तत्र उपरिष्टात् अधः इक्षुमती नदी प्रसरति। तस्याः इक्षुमत्याः नद्याः मध्ये सांकाश्यापुरी वर्तते, विमानमिव वर्तते। तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समे मतः। सः एतस्य यज्ञस्य रक्षकः, बहुकाल प्रभृति सः रक्षकः आसीत्, इदानीमपि सः अस्ति, तमपि अहं द्रष्टुमिच्छामि। प्रीतिं सोऽपि महातेजाः इमां भोक्ता मया सह अहं मम सोदरं बहु प्रेम्णा पश्यामि। अतः मम यथा सन्तोषः भवति, मम सोदरस्यापि तथा सन्तोषः भवेत्। अतः तेन सह सन्तोषं प्राप्नुयात्। मया सह भोक्ता इमां प्रीतिं भोक्ता नाम इमां नाम विवाह विषयां प्रीतिं मनस्येव स्थापितवान्। तस्याः पुत्र्योः अपि विवाहः भवति चेत् सम्यक्। तस्यापि पुत्र्यौ स्तः माण्डवी श्रुतकीर्तिरिति। अतः तयोरपि विवाहः भवतु इति अत्र सूचनं। मया सह इमां प्रीतिं नाम विवाहजनितां प्रीतिं भोक्ता सः प्राप्नोतु, मया सह सन्तोषं प्राप्नोतु इति चिन्तयति।
ज्ञायते वा श्रूयते वा? आं महोदय। जनकः वदति खलु महोदय? जनकः वदति खलु? जनकः एव वदति शतानन्दम्। जनकः शतानन्दं प्रति वदति किल महोदय? आम्। धन्यवादः। मध्ये मध्ये धन्यवादाः नावश्यकाः, वयं सर्वेपि धन्याः। रामायणं पठामः। अतः यज्ञगोप्ता सः तम् अहं द्रष्टुम् इच्छामि। एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिदव्यग्राः जनकस्तान् समादिशत्। एवं यदा शतानन्दं प्रति उक्तवान्, समीपे एव विद्यमानाः कार्यकर्तारः सेवकाः शीघ्रम् आगताः जनकस्य समीपे। शासनात् तु नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा। इन्द्रस्य आज्ञया उपेन्द्रं विष्णुं यथा देवाः गत्वा आनयन्ति, तथा नरेन्द्रस्य जनकस्य क्षीरध्वजनामकस्य नरेन्द्रस्य जनकस्य सोदरस्य ग्रामं कुशध्वजाख्य सोदरस्य ग्रामं शीघ्रवाजिभिः ते सर्वेपि गताः। शासनात् तु नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुम् इन्द्राज्ञया यथा। विष्णुः उपेन्द्रः, इन्द्रस्य आज्ञया विष्णुं प्रति देवाः यथा गच्छन्ति, तथा नरेन्द्रस्य क्षीरध्वजस्य जनकस्य आज्ञया कुशध्वजस्य जनकस्य समीपं शीघ्रवाजिभिः एते नरेन्द्रस्य जनकस्य सेवकाः गताः। तद्वृत्तं नृपतिः श्रुत्वा निवेदयन् यथा वृत्तं सांकाश्यां ते समागम्य ददृशुश्च कुशध्वजं। निवेदयन् यथा वृत्तं जनकस्य च चिन्तितं। सांकाश्यां नगरीं गत्वा ते कुशध्वजं महाराजं जनकं दृष्टवन्तः। यथा वृत्तं यद्यदभवत् तत्सर्वमपि जनकस्य चिन्तनमपि सर्वमपि उक्तवन्तः। तद्वृत्तं नृपतिः श्रुत्वा दूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आजगाम कुशध्वजः। तदानीं कुशध्वजः अपि आगतवान्, आजगाम, शीघ्रम् आगतवान्। निवेदयन् यथा नृपतिः श्रुत्वा दूतश्रेष्ठैः महाजवैः उक्तं विषयं श्रुत्वा आज्ञया नरेन्द्रस्य क्षीरध्वजस्य महाराजस्य अग्रजस्य आज्ञया कुशध्वजः अनुजः जनकः आजगाम, आगतवान्। सददर्श महात्मानं जनकं धर्मवत्सलं सोऽभिवाद्य शतानन्दं जनकं चातिधार्मिकम्। राजार्हं परमं दिव्यम् आसनं सोऽध्यरोहत। सददर्श महात्मानं जनकं धर्मवत्सलं। धर्मे एव वत्सवत् बुद्धिं करोति, धर्मं वत्सवत् परिपालयति। यथा गौः वत्सम् अत्यन्तं प्रेम्णा पश्यति, तथा धर्मम् एव वत्सवत् परिपालयति। यथा अक्षजं तन्माता धर्मेण यथा परिपालयति, तथा परिपालयति राजा धर्ममपि। विष्णुं जनकं धर्मवत्सलं सोऽभिगम्य सोऽभिवाद्य शतानन्दं जनकञ्च अतिधार्मिकं। सः अपि अभिवाद्य नमस्कारं कृत्वा शतानन्दं जनकम् अतिधार्मिकं शतानन्दं जनकं नमस्कृत्य राजार्हं परमं दिव्यम् आसनं अध्यरोहत। अग्रजः यथा अनुजः अपि तथैव। अतः राजभिः अर्हं स्थानं
उन्नतम् आसनं सः अधिरुह्य उपविष्टवान्। एवं सोदरम् अतीव प्रेम्णा दृष्टवान् जनकः। उपविष्टा उभौ तौ तु भ्रातरौ अमितद्युति प्रेषयामास चतुर्वीरौ मन्त्रिश्रेष्ठं सुदामनम्। तदनन्तरम् एतौ द्वौ अपि सोदरौ उपविष्टौ मन्त्रिश्रेष्ठं सुदामनः इति एकः मन्त्री, तं सुदामनं मन्त्रिश्रेष्ठं अत्यन्तं दमनं यस्य वर्तते, इन्द्रियनिग्रहः यस्य वर्तते, सः सुदमनः। सुदमन एव सुदामनः, दमन एव दामनः। एवं रीत्या सः अथवा सुष्ठु दामा हारः यस्य वर्तते सः सुदामनः। तादृशः मंत्री मंत्रिश्रेष्ठं सुदामनं प्रेषितवन्तौ। गच्छ मंत्रिपते शीघ्रं इक्ष्वाकुम् अमितप्रभम्। इक्ष्वाकु महाराजं दशरथम् अमितप्रभं महाकान्तियुक्तं तं आगच्छ, आनय, समन्वितम्। इक्ष्वाकु अमितप्रभं महाप्रभाशालिनम् इक्ष्वाकुं त्वं गच्छ, तस्य समीपं गच्छतु। सः तत्र अस्माभिर्दत्ते अतिथिगृहे निवासं करोति दशरथः पुत्रैः सह। अतः आत्मजैः सह दुर्धर्षम् आनयस्व समन्त्रिणम्। अस्माभिः उक्तमिति उक्त्वा तं महोदयम् आह्वयतु अत्र। तं मंत्री तं दशरथं तत्पुत्रैः सह अस्माकं यज्ञवाटिका समीपे आगम्यतामिति उच्यताम्। औपकार्यां स गत्वा तु रघूणां कुलवर्धनं ददर्श शिरसा चैनम् अभिवाद्येदमब्रवीत्। औपकार्या, औपकार्या नाम उपक्रियते अत्र इति औपकार्या। अतिथिगृहस्यैव नामान्तरम् औपकार्या। अतः औपकार्यां गत्वा, उपकारः यत्र भवति तत् स्थानम् औपकार्यम्। औपकार्या इति तस्य स्थानस्य नाम, अतिथिगृहस्य नाम। तत्र गत्वा रघूणां कुलवर्धनं दशरथं ददर्श शिरसा चैनम् अभिवाद्य इदमब्रवीत्। तं दशरथं दृष्टवान्, अभिवाद्य नमस्कृत्य इदम् अब्रवीत्, एवम् उक्तवान्। अयोध्याधिपते वीर वैदेहो मिथिलाधिपः सत्त्वां द्रष्टुं व्यवसितः सोपाध्याय पुरोहितम्। हे अयोध्याधिपते वीरा, हे दशरथ महाराजा, वैदेहः मिथिलाधिपतिः, मिथिलानगर्याः अधिपतिः वैदेहः, विदेह महाराजः, देहाभिमानरहितः एषः जनकः, सः त्वां द्रष्टुं व्यवसितः, निश्चितवान्, त्वां द्रष्टुं निश्चितवान् सोपाध्याय पुरोहितं। भवान् एकाकी नागच्छतु, भवदुपाध्यायान् गृहीत्वा आगच्छतु, भवत्पुरोहितानपि गृहीत्वा आगच्छतु। वत्स, वत्से, स्नेहे शृणोति वा? आं शृणोमि अन्ये सर्वेपि शृण्वन्ति वा? आं शृण्वन्तु। उत्तमम्। सन्देहः कोऽपि जायते चेत् पृच्छन्तु। वाक्यं वाक्यविदां राजा च मन्त्रिसहितः सबन्धुरा अगमत् तत्र जनको यत्र वर्तते। मन्त्रिश्रेष्ठवच श्रुत्वा राजा सर्षिगणस्तदा। मन्त्रिश्रेष्ठस्य सुदामनस्य वचनं श्रुत्वा राजा सर्षिगणः ऋषिगणैः सहितः वसिष्ठादिभिः ऋषिगणैः सहितः सहितः सन् सः सबन्धुः बन्धुभिश्च सहितः सन् अगमत् तत्र जनकः यत्र वर्तते। यत्र जनकः वर्तते तत्र अगमत्, तत्र गतवान्। अगमत् सबन्धुरगमत् तत्र जनको यत्र वर्तते। राजा च मन्त्रिसहितः
सोपाध्याय सबान्धवः वाक्यं वाक्यविदां श्रेष्ठः वैदेहमिदमब्रवीत्। सर्वेषां समावेशः जातः। मंत्री सहितः राजा जनकः उपाध्याय सहितः शतानंद सहितः बंधुभिः सहितः सः अपि उपविष्टवान् एकस्मिन् भागे। अस्य अन्यस्मिन् भागे दशरथः मंत्री सहितः उपाध्याय सहितः अन्य भागे उपविष्टवन्तः। एतदेव अत्र निश्चितार्थः जायमानः अस्ति। विदितं ते महाराज इक्ष्वाकुकुल दैवतम। हे महाराजा इक्ष्वाकुकुल दैवतम विदितं ते वक्ता सर्वेषु कृत्येषु वसिष्ठो भगवान् ऋषिः। हे महाराजा इक्ष्वाकुकुल दैवतम एतत्। एतत् नाम अयम् अयं वसिष्ठः इक्ष्वाकुकुलस्य सर्वस्यापि दैवतम्। इक्ष्वाकुवंशस्य सर्वस्यापि सः देवता। वयं तथा तं पुरोहितं वयं चिन्तयामः। अतः वक्ता सर्वेषु कृत्येषु कर्तव्येषु कार्येषु सः एव प्रमाणम्। वयं किमपि न वदामः, वसिष्ठस्य वचने वयं तिष्ठामः। अस्माकं कुलम् आनुवंशिकं क्रमं सर्वं सः एव जानाति। विश्वामित्राभ्यनुज्ञातः सः सर्वैर्महर्षिभिः एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथा क्रमं। मम क्रमं मम परिचयं मम पूर्वेषां क्रमं एषः विश्वामित्रेण अभ्यनुज्ञातः सन्। यदि विश्वामित्र महर्षिः अंगीकरोति तर्हि यतः सः सारथिः इदानीं विश्वामित्रः, अतः विश्वामित्र महर्षिः यदि अंगीकरोति तर्हि एषः सर्वं वदिष्यति। तूष्णीम् एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथाक्रमम्। अन्ये महर्षयः सन्ति, आवश्यकतायां ते सहकारं करिष्यन्ति। एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथाक्रमम्। तूष्णीं भूते दशरथे वसिष्ठो भगवान् ऋषिः उवाच वाक्यं वाक्यज्ञः वैदेहं सपुरोधसम्। एवमुक्त्वा दशरथ महाराजः तूष्णीं स्थितः। एवं तूष्णीं भूते सति स्थितवती वसिष्ठः भगवान् ऋषिः एवं उक्तवान्। वाक्यज्ञः सम्यक् वक्तुं शक्नोति सः। अतः वक्तुं शक्तः सः कुलक्रमं वंशक्रमं सर्वमपि परिचितं करोति। तदेव निश्चितार्थः। कन्यागृहे गत्वा वरजनाः वयं याचामहे अस्माकं पुत्रस्य कृते इति वदेयुः। तथैव अत्र उच्यते। उवाच वाक्यं वाक्यज्ञः वैदेहं सपुरोधसं। सः वसिष्ठः वैदेहं विदेहमहाराजं जनकं सपुरोधसं मन्त्रिसहितं एवं पुरोहितसहितं, पुरोहितः शतानन्दः, शतानन्देन सहितं तं विदेहं वैदेहं जनक महाराजम् एवं उक्तवान् आरब्धवान्। अस्माकं वंशः एतादृशः, अस्माकं पूर्वजाः सर्वे धर्मपरायणाः इति वंशक्रमं वदति। अव्यक्तप्रभवो ब्रह्मा शाश्वतो नित्य अव्ययः। अव्यक्तप्रभवः ब्रह्म। अव्यक्तात् वयं न जानीमः, कस्माच्चित् अव्यक्तात् परमात्मस्वरूपात् ब्रह्मपदार्थात् ब्रह्मा चतुर्मुखः जातः। शाश्वतः चतुर्मुखः अव्ययः नित्यः जातः। तस्मान् मरीचिः संजज्ञे तस्य पुत्रः मरीचिः। मरीचेः कश्यपः सुतः, मरीचेः पुत्रः कश्यपः। विवस्वान् कश्यपात् जातः, कश्यपस्य पुत्रः विवस्वान्। मनुर्वैवस्वतः स्मृतः, वैवस्वतः पुत्रः मनुः, तस्य नाम वैवस्वतमनुः। मनुः प्रजापतिः पूर्वं
प्रथमं प्रजापतिः सः एव मनुः अभवत्। प्रथम मनुष्यः अभवत् सः मनुः। इक्ष्वाकुश्च मनोः सुतः, मनोः पुत्रः इक्ष्वाकुः। तमिक्ष्वाकुम् अयोध्यायां राजानं विद्धि पूर्वकम्। अस्माकं प्रथम राजा इक्ष्वाकुः अयोध्यायां प्रथमं राजा। किं शृण्वन्ति वा वत्साः? धारारूपेण वदामि इति कृत्वा निद्रां कुर्वन्ति वा? किं कुर्वन्ति वदन्तु? न महोदय, अहं निद्रां न करोमि। भवतामपि निद्रा नास्ति वा? महोदय, अहं निद्रां न करोमि। महोदय वयं शृणुमः। सावधानाः शृण्वन्ति वा? वयं शृणुमः, निद्रां न कुर्मः। अतीव सन्तोषः। भवतां धन्यवादः। सर्वेषामपि एवमेव उत्तमः विवाहः भारतीयविवाहः भवतु इति आशीर्वचनं करोमि। भूते दशरथे मनुः प्रजापतिः पूर्वं। प्रथम प्रजापतिः मनुः, प्रथम नरेश्वरः राजा इत्यर्थः। इक्ष्वाकुश्च मनोः सुतः, मनोः पुत्रः इक्ष्वाकुः। तमिक्ष्वाकुम् अयोध्यायां राजानं विद्धि पूर्वकं। तत्पूर्वं ते कुत्र स्थितवन्तः इति न जानीमः। इक्ष्वाकुस्तु अयोध्यायां प्रपंचस्य मध्यस्थानम् अयोध्या। अयोध्या एव राजधानी सर्वेषाम्। इदानीं राजधान्यः अन्याः क्रियन्ते, किन्तु अयोध्या एव राजधानी। विश्वस्य सर्वस्यापि मध्यप्रदेशे तिष्ठति अयोध्या। इदानीं पुनरपि तथा श्रीरामस्य मन्दिरनिर्माणं भवति। तदनन्तरम् अयोध्या एव पुनः राजधानी भवति। रामम् अनुसृत्य वयं सर्वेपि राज्यपरिपालनं करिष्यामः। एतादृशं संकल्पं सर्वेपि वयं कुर्मः। अतः अयोध्यायां राजानं विद्धि पूर्वकम्। इक्ष्वाकोस्तु सुतः श्रीमान् कुक्षिरित्येव विश्रुतः। इक्ष्वाकोः पुत्रः कुक्षिः। कुक्षेरथ आत्मजः श्रीमान् विकुक्षिरुदपद्यत। कुक्षेः पुत्रः विकुक्षिः। विकुक्षेस्तु महातेजाः बाणः पुत्रः प्रतापवान्। विकुक्षेः पुत्रः बाणः। अन्यः बाणः वर्तते, सः राक्षसबाणः। एषः देवबाणः। अतः देवतास्वरूपः देवतालक्षणवान् बाणः एषः विकुक्षिपुत्रः। बाणस्य च महातेजाः अनरण्यः प्रतापवान्। बाणस्य महातेजाः अनरण्यः। अनरण्यः इत्युक्ते अरण्यं किमपि नास्ति तस्य, सर्वं राज्यमेव तस्य। नाम अरण्यमपि परिपालयति इत्यर्थः। अरण्येपि जनाः सञ्चारं कर्तुं शक्नुवन्ति। तथा आधुनिककाले यथा मार्गाः क्रियन्ते तथा सम्यक् मार्गान् कृतवान् सः। अनरण्यात् पृथुर्जज्ञे। अनरण्यस्य पुत्रः पृथुः। त्रिशङ्कुस्तु पृथोरपि। पृथुचक्रवर्तिनं वयं जानीमः। तस्य पुत्रः त्रिशङ्कुः। त्रिशङ्कुकथां वयं सम्यक् ज्ञातवन्तः। त्रिशङ्कोरभवत् पुत्रः। तदानीं वसिष्ठविश्वामित्रयोः निरोधः अभवत् इत्यपि वयं ज्ञातवन्तः खलु। सोऽपि अयोध्याधिपतिरेव त्रिशङ्कुः। त्रिशङ्कोरभवत् पुत्रः, सोऽपि महादानपरः त्रिशङ्कुः। त्रिशङ्कोरभवत् पुत्रः धुन्धुमारो महायशाः। त्रिशङ्कुः शरीरेण स्वर्गं प्राप्तुम् इष्टवान् खलु। तस्य पुत्रः इतोपि दोषम् अधिकं कृतवान्, अराज्यकं कृतवान्। अतः सः धुन्धुमारः इति तस्य नाम कृतवन्तः। धुन्धुमारात् महातेजाः युवनाश्वो महारथः। पुनः पौत्रः उत्तमः जातः, तस्य युवनाश्वः इति नाम। युवनाश्वसुतश्च आसीत् मान्धाता पृथिवीपतिः। युवनाश्वस्य पुत्रः यौवनाश्वः इत्यपि वदन्ति। सः मान्धाता इत्यपि नामान्तरं प्राप्तवान्। पृथिवीपतिः। मान्धातुस्तु सुतः श्रीमान् सुसन्धिरुदपद्यत। मान्धातोः पुत्रः, मान्धातुः पुत्रः सुसन्धिः। इंद्रः मान्धाता महाशक्तिमान्। सः युवनाश्वः स्वयं गर्भं धारितवान्। युवनाश्वः स्वयं गर्भं धारितवान्।
तस्य शस्त्रचिकित्सां कृत्वा नाम युवनाश्वः किं कृतवान्? भार्यया पातव्यं जलं रात्रौ यज्ञं कृत्वा यज्ञप्रसादरूपं जलं तत् अभिमन्त्रितं जलं पिपासा पीडितः युवनाश्वः पीतवान्। यदा पिपासा पीडितः सः पीतवान् तदानीं प्रातःकाले ऋत्विजः सर्वेपि पृष्टवन्तः अत्र जलम् अस्माभिः अभिमन्त्रितं खलु किमभवत् इति। सः उक्तवान् अहं पीतवान् रात्रौ इत्युक्तवान् युवनाश्वः। अरे रे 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 भवान् पीतवान् वा? पत्न्या पातव्यं, भवान् कथं पीतवान् इति उक्तवन्तः। आश्चर्यं प्राप्नुवन्तु किन्तु अंगुलिं मुखे अन्तः न प्रवेशयन्तु। अतः एवं युवनाश्वः तथा जलं पीतवान् कृत्वा पुंसवन जलं पीतवान् इति कृत्वा सः एव गर्भधारणं कृतवान्। तस्यैव गर्भः अभवत्। तर्हि गर्भः अभवत् तर्हि कथं तस्य कथं जन्म भवति इत्युक्ते तस्य शरीरं छित्त्वा पुत्रं बहिरानीतवन्तः। मान्धातुस्तु तस्य तदा इन्द्रं प्रार्थितवन्तः। इन्द्रः आगत्य शस्त्रचिकित्सां कृतवान् युवनाश्वस्य। तत्र उत्पन्नः बालकः। तर्हि एतस्य बालस्य कथं क्षीरम् इति एकः सन्देहः आगतः। तर्हि युवनाश्वस्य पितुः क्षीरं नास्ति कथम् इत्युक्ते इन्द्रः उक्तवान् चिन्तां न करोतु इति स्व अङ्गुलिं दत्त्वा पिबतु पिबतु इति मां धाता एषः बालकः इति पिबतु रे इति मुखे एवं स्थापितवान्, अङ्गुलिं स्थापितवान्। तथा च मान्धाता अभवत्। मान्धाता इति महान् तेजस्शाली सः इन्द्रेण स्वयं दत्तं क्षीरं पीतवान् इति कृत्वा सः महाचक्रवर्ती, मान्धातृ महाचक्रवर्ती इति वदन्ति। मान्धातुस्तु सुतः श्रीमान् सुसन्धिरुदपद्यता। मान्धातुः सुतः सुसन्धिः, सुसन्धेरपि पुत्रौ द्वौ ध्रुवसन्धिः प्रसेनजित्। सुसन्धेः पुत्रः नास्ति, लेदु यन्त्रं नास्ति, विद्युत् नास्ति, एतत् कल्पित विद्युत्। तर्हि अत्र आगत्य उपविशन्तु, अत्रैव निःश्रेण्याम् अत्र उपविशन्तु निःश्रेण्याम्। सुसन्धिरुदपद्यता सुसन्धेरपि पुत्रौ द्वौ ध्रुवसन्धिः प्रसेनजित्। बाबू एकम् आसनं ददातु। सुसन्धेस्तु सुसन्धेः पुत्रः ध्रुवसन्धिः प्रसेनजित् द्वौ यशस्वी ध्रुवसन्धेस्तु भरतो नाम नामतः। पूर्वकालेपि एकः ध्रुवसन्धेः पुत्रः भरतः नाम एकः महाराजः आसीत्। भरतात्तु महातेजाः असितो नाम जायत। भरतस्य असितः इति पुत्रः। यस्यैते प्रतिराजानः उदपद्यन्त शत्रवः। असितस्य महाराजस्य सर्वेपि शत्रवः जाताः अयोध्याधिपतेः। तदानीं सः बलहीनः इति सर्वेपि चिन्तयित्वा सर्वेपि शत्रवः अभवन्। हैहयाः तालजङ्घाश्च शूराश्च शशबिन्दवः तांश्च स प्रतियुध्यन् वै युद्धे राजा प्रवासितः। सर्वैः सह युद्धं कृत्वा सः राजा प्रवासं कृतवान्। तान् जेतुं न शक्तः। हिमवन्तमुपागम्य भार्याभ्यां सहितस्तदा। भार्याभ्यां सहितः सः हिमवन्तम् उपागतवान्। भार्याभ्यां सहितः। असितो अल्पबलो राजा कालधर्ममुपेयिवान्। सः कालधर्मं प्राप्तवान्। सः कालधर्मं प्राप्तवान् इत्युक्ते मरणं प्राप्तवान्। कालधर्ममुपे द्वे चास्य भार्ये गर्भिण्यौ
बभूवतुरिति श्रुतिः। द्वेपि गर्भिण्यौ जातौ जाते तस्य भार्ये द्वे अपि एका गर्भविनाशार्थं सपत्न्यै सगरं ददौ। एका मम पुत्र एव भवेत् एतस्याः पुत्रः न भवतु इति एका भार्या किं कृतवती अन्यस्याः द्वितीयायाः सपत्न्याः उदरे विषं दत्तवती। ओ भवती गर्भवती सम्यक् एतद् मधुरम् आहारं स्वीकरोतु इति उक्त्वा विषं दत्तवती। गर्भविनाशानार्थं सपत्न्यै सगरं ददौ। सगरं क्षीरं ददौ इत्यर्थः। गरयुक्तं विषयुक्तं क्षीरं ददौ। ततः शैलवरे रम्ये बभुव अभिरतो मुनिः। तत्र पर्वते एव निवासं कृतवान् सः मौनम् आस्थितवान्। एकः महर्षिः तत्र वर्तते भार्गवः। भार्गवश्च्यवनो नाम हिमवन्तमुपाश्रितः। च्यवनः బాబు వారికి ఆసనం అక్కడ కూర్చుంటారు. ఇదే ఆసనం ఇది తీసుకెళ్ళచ్చు. భార్గవః అక్కడ తాళపు చెవి లక్ష్మి అనే అమ్మాయి దగ్గర ఉంటుందని చెప్పండి మీ భవనానికి. లక్ష్మి అనే అమ్మాయికి ఇచ్చాను, అది బాగు చేసి కడిగించమని. भार्गवश्च्यवनो नाम हिमवन्तमुपाश्रितः। वयं भार्गवगोत्राः, अस्माकं वेङ्कटमहोदयः अपि भार्गवगोत्रः। एते अस्माकं पूर्वजः एतत् रक्षणं कृतवान्, गर्भरक्षणं कृतवान् सः महर्षिः। भार्गवः च्यवनो नाम भृगुवंशे उत्पन्नः च्यवनमहर्षिः नाम हिमवन्तम् उपाश्रितः। सोऽपि हिमवत्पर्वते आसीत्। तत्र चैका महाभागा भार्गवं देववर्चसं ववन्दे पद्मपत्राक्षी काङ्क्षन्ती सुतमुत्तमं। सा भक्ता या विषं स्वीकृतवती, सपत्न्या दत्तं विषं खादितवती, सा ज्येष्ठा। अतः सा किं कृतवती, विषम् इति न जानाति, किन्तु मम उदरे कापि पीडा वर्तते, एतस्य पुत्रस्य तु रक्षणं भवता कर्तव्यमिति तं च्यवनमहर्षिं प्रार्थितवती। च्यवनमहर्षिः आयुर्वेदे महाप्रवीणः। अतः च्यवनं प्रार्थितवती। ववन्दे पद्मपत्राक्षी काङ्क्षन्ती सुतमुत्तमं। तं ऋषिं साभ्युपागम्य कालिन्दी चाभ्यवादयत्। तस्याः नाम कालिन्दी। सा कालिन्दी ऋषिम् अभ्यवादयत्, नमस्कारं कृतवती, अभ्यवादयत्। स ताम् अभ्यवदत् विप्रः पुत्रेप्सुं पुत्रजन्मनि कर्तव्ये प्राप्तव्ये पुत्रेप्सुं ताम् अब्रवीत्। ताम् उक्तवान्, तां कालिन्दीम् उक्तवान् विप्रः च्यवनः। तव कुक्षौ महाभागे सुपुत्रः सुमहाबलः महावीर्यः महातेजः अचिरात् संजनिष्यति। तवा एकः पुत्रः भविष्यति, भयं न करोतु वत्से इति अस्माकं गोत्र ऋषिः च्यवनः उक्तवान् तां प्रति। महावीर्यो महातेजाः अचिरात् संजनिष्यति, भविष्यति महातेजशाली पुत्रः। गरेण सहितः श्रीमान् मा शुचः कर्म कमले क्षणे। हे कमलनेत्री, कमल सदृश नेत्री, कदा अहं पुत्रं पश्यामि इति एवं नेत्रं दर्शयति खलु, चिंतां न करोतु। गरेण सहितः पुत्रः जायते, विषेण सहितः पुत्रः भवति। च्यवनं च नमस्कृत्य राजपुत्री पतिव्रता पत्या विरहिता, तस्मात्
पुत्रं देवी व्यजायत। एतदन्तरे पतिः दिवङ्गतः, पुत्रः उत्पन्नः, पतिः दिवङ्गतः। देवी व्यजायत, सा देवी प्रसवं प्राप्तवती। सपत्न्या तु गरस्तस्यै दत्तो गर्भजिगांसया। सपत्न्या अन्यया अकालिन्द्या विषं दत्तं। सह तेन गरेणैव संजातः सगरोऽभवत्। तेनैव सह संजातः सगरः अभवत्। पश्यतु, सगरः महान् गरेण सहितः उत्पन्नः। आधुनिके अधुना काले सर्वेपि पुत्राः पुत्र्यः सगराः एव जायन्ते। भारतीय औषधं न खादित्वा पाश्चात्य औषधमेव स्वीकृत्य गरयुक्ताः जायन्ते। अतः एव उत्तम भारतीय आहारं, भारतीय पद्धतिं न चिन्तयन्ति चेत् गरभावाः, विषभावाः, विष चिन्तनाः पुत्राः जायन्ते। सह तेन गरेणैव संजातः सगरो भवी अभवत्। सगरस्य असमञ्जस्तु असमञ्जात् अथ अंशुमान्। तस्य सगरस्य असमञ्जः पुत्रः दुष्टः सः, तथापि तपस्वी सः। असमञ्जात् अथ अंशुमान्। दिलीपः अंशुमतः पुत्रः, दिलीपस्य भगीरथः। भगीरथः गंगाम् आनीतवान्, कथां ज्ञातवन्तः खलु। भगीरथात् ककुत्स्थः उत्पन्नः, ककुत्स्थाश्च रघुस्तथा। रघोस्तु ककुत्स्थात् रघुः अभवत्। रघोस्तु पुत्रस्तेजस्वी प्रवृद्धः पुरुषादकः। पुरुषादः इति एकः पुत्रः जातः। कल्माषपादोऽप्यभवत्। तस्यैव नामान्तरं कल्माषपादः इत्यपि। सः शापेन पुरुषादः राक्षसः जातः। कल्माषपादोऽप्यभवत्। गुरुं शप्तवान् सः, गुरुः तं शप्तवान्। एवम् अभवत्। वसिष्ठस्य कल्माषपादस्य च युद्धम् अभवत् पूर्वं। तस्माज्जातस्तु शङ्कणः। सुदर्शनस्य शङ्कणस्य सुदर्शनः पुत्रः। अग्निवर्णः सुदर्शनात्, सुदर्शनात् अग्निवर्णः इति पुत्रः। रघुवंश काव्यमनुसृत्य अग्निवर्णः अन्तिमः, किन्तु अग्निवर्णः अत्र मध्ये वर्तते रामायणे। शीघ्रगस्तु अग्निवर्णस्य, अग्निवर्णस्य पुत्रः शीघ्रगः। शीघ्रगस्य मरुः सुतः। मरोः प्रशुश्रुकः तु आसीत्। मरोः प्रशुश्रुकः पुत्रः। प्रशुश्रुकस्य अम्बरीषः प्रशुश्रुकात्। अम्बरीष चरित्रं वयं ज्ञातवन्तः। अम्बरीषस्य पुत्रो भूत् नहुषश्च महीपतिः। तदानीम् अम्बरीषस्य यज्ञे विश्वामित्रः एतावत्पर्यन्तमपि सः तपः कृतवान् एव। अम्बरीषस्य पुत्रो भूत् नहुषश्च महीपतिः। नहुषस्य ययातिस्तु, नहुषस्य ययातिः पुत्रः। अत्र सूर्यवंशराजाः चन्द्रवंशराजाश्च मिलिताः सन्ति। ययातिस्तु नाभागस्तु ययातिजः। स एव ययातिना अनेक ययातयः भवन्ति इति चिन्तनीयम्। नहुषस्य पुत्रः ययातिः, ययातिजः नाभागः। नाभागस्य बभूव अजः, नाभागस्य पुत्रः अजः। अजात् दशरथो भवत्। अजात् एष दशरथः। अस्मात् दशरथात् जातौ भ्रातरौ रामलक्ष्मणौ। एतौ रामलक्ष्मणौ भ्रातरौ अस्मात् दशरथात् जातौ। आदिवंश विवृद्धानां संज्ञां परमधर्मिणां इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोरर्थे त्वत्सुते वरये नृपा। सदृशाभ्यां नरश्रेष्ठ सदृशे दातुमर्हसि। वसिष्ठः पूर्वमेव श्रुतवान् तत्र अन्या पुत्री वर्तते इति, ऊर्मिला अस्ति इति ज्ञातवान्। अतः सः किमुक्तवान् इत्युक्ते, रामः आगतवान्, लक्ष्मणश्च आगतवान्, एतौ एतादृश उत्तमवंशे उत्पन्नौ अत्यन्तं वीरौ शुद्धौ। अस्माकं वंशः शुद्धः। वयं दोषमपि उक्तवन्तः, गुणमपि उक्तवन्तः। भवन्तः सम्यक् आलोचयन्तु,
अस्माकं कृते भवतां पुत्री द्वयम् अस्माकं पुत्रद्वयस्य कृते इदानीं रामः लक्ष्मणश्च द्वौ आगतौ एकं त्यक्त्वा पुनः अन्यस्य केवलस्य एकस्य रामस्य विवाहः किं लक्ष्मणस्यापि भवतु विवाहः इति उद्देशं प्रथमं प्रकटितवान् वसिष्ठः। ओम तत्सदित्यार्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 7तमः सर्गः। हरि ओम। एवं ब्रुवाणं जनकः प्रत्युवाच कृताञ्जलिः। एवम् उक्तवन्तं दशरथं कृताञ्जलिः सन् जनकः प्रत्युवाच श्रोतुमर्हसि भद्रन्ते कुलं नः परिकीर्तितम्। ओहो भवन्तः भवतां कुलम् उक्तवन्तो वा? अस्माकं कुलमपि अहमेव वदामि इति सः स्वयं वदति। प्रधाने हि मुनिश्रेष्ठ कुलं निरवशेषतः वक्तव्यं कुलजातेन तन्निबोध महामते। कुल उत्तम कुले जातेन उत्तम कुलस्य पूर्व चरित्रं सर्वं पूर्व कुल जनानां परंपरां वयं वदामः। एषः संप्रदायः। राजा भूत् त्रिषु लोकेषु इति जनकः स्वयमेव स्वकीय वंशवर्णनं करोति। राजा भूत् त्रिषु लोकेषु विश्रुतस्वेन कर्मणा निमिः परमधर्मात्मा सर्वसत्त्ववतां वरः। निमिः इति इदानीं दशरथ पक्षे के सन्ति जनक पक्षे के सन्ति? वयं जनकपक्षे एकवारं विभागं कुर्वन्तु। वयं जनकपक्षे वयं सीतामाता पक्षे दशरथ पक्षे के जनक पक्षे के दशरथ पक्षे वदन्तु। अहं दशरथ पक्षे अस्मि अहं दशरथ पक्षे अस्मि। वयं जनकपक्षे महोदय। जनकपक्षे महोदय भवान् किं पक्षे अस्ति? भवान् किं पक्षे? अनीशः किं पक्षे अस्ति भवान्? अहं दशरथ पक्षे। महोदय भवान् किं पक्षे? स्नेहा भवती किं पक्षे? सीतापक्षे महोदय। सीता जनकपक्षे। जनकपक्षी महोदय जनकपक्षे। महोदय भवान् किं पक्षे अस्ति? महोदय दशरथ पक्षे। भवान् अस्तु। भवान् किं? शैलजा माता कस्मिन् पक्षे? दशरथ महाराज महोदय राम पक्षे। दशरथ महाराज राहुल दशरथ महाराज दशरथ पक्षे। दशरथ महोदय स्वस्ति। आम्। इंद्रघंटी माता कस्य पक्षे? दशरथ पक्षे। दशरथ स्वस्ति। दशरथ पक्षे। एवं कुवला कस्य पक्षे? दशरथ पक्षे। स्वस्ति। दशरथ पक्षे। एवं रसेश्वरा कस्य पक्षे? दशरथ पक्षे अस्मि। स्वस्ति। गीता आस्तिन वेंकट पक्षे? जनकस्य वेंकट महोदय। नास्तु। अस्तु। इदानीं भावना कस्य पक्षे? जयलक्ष्मी माता कस्य पक्षे? नीडद्दा। भवतु। ये तौ उभय पक्षे ते ये नोक्तवन्तौ ते उभय पक्षे भवतः। अस्तु। इदानीं पक्षे भवान् किं पक्षे? भवान् किं पक्षे अस्ति? अहं किं पक्षे? अहम् इदानीं जनकपक्षः अल्पः अस्ति, अतः अहं जनकपक्षे भवामि। महोदय श्रोतुमर्हसि भद्रं ते कुलं नः परिकीर्तितं। राजा भूत् निमिः परमधर्मात्मा सर्वसत्त्ववतां वरः। निमिः धर्मात्मा अस्माकं कुलस्य पूर्वजः। तस्य पुत्रो मिथिर्नाम जनको मिथिपुत्रकः। तस्य पुत्रः मिथिः इत्यभवत्। एतेषां चरित्रं बहु वक्तव्यं, किन्तु समयः अल्पः भवति, अतः वयं न वदामः। मिथिपुत्रकः जनकः। प्रथमो जनको राजा जनकात् अपि उदावसुः। प्रथमजनकः सः जनक इत्येव तस्य नाम। तस्य
पुत्रः उदावसुः उदावसोस्तु धर्मात्मा जातो वै नन्दिवर्धनः उदावसुरपि जनकः इत्युच्यते तस्य पुत्रः नन्दिवर्धनः सोऽपि जनकः इत्युच्यते जनकतः सर्वेपि जनकाः जाताः ते वैराग्यज्ञानसम्पन्नाः नन्दिवर्धसुतः शूरः सुकेतुर्नाम नामतः नन्दिवर्धस्य पुत्रः सुकेतुः सुकेतोरपि धर्मात्मा देवरातो महाबलः देवरातः सुकेतोः पुत्रः देवरातस्य राजर्षेः बृहद्रथ इति स्मृतः देवरातस्य पुत्रः बृहद्रथः देवरातस्य कृते एव देवाः शिवस्य धनुः दत्तवन्तः जय जय जयम जय देवराज देवरातस्य राजर्षेः बृहद्रथ इति स्मृतः बृहद्रथस्य शूरोऽभूत् महावीरः प्रतापवान् बृहद्रथस्य महावीरः शूरः इति पुत्रः अभवत् महावीरः अभवत् महावीरस्य धृतिमान् पुत्रः सुधृतिः सत्यविक्रमः सुधृतिः इति तस्य नाम सुधृतेरपि धर्मात्मा धृष्टकेतुस्तु धार्मिकः सुधृतिपुत्रः धृष्टकेतुः धृष्टकेतोश्च राजर्षेः हर्यश्व इति विश्रुतः धृष्टकेतुराजर्षिः हर्यश्वः हर्यश्वस्य मरुः पुत्रः हर्यश्व पुत्रः मरुः मरोः पुत्रः प्रतीन्धकः मरोः पुत्रः प्रतीन्धकस्य धर्मात्मा राजा कीर्तिरथः सुतः प्रतीन्धकस्य पुत्रः कीर्तिरथः पुत्रः कीर्तिरथस्यापि देवमीढ इति स्मृतः कीर्तिरथस्य पुत्रः देवमीढः देवमीढस्य विबुधः विबुधस्य महीध्रकः देवमीढस्य पुत्रः विबुधः विबुधस्य पुत्रः महीध्रकः महीध्रकसुतो राजा कीर्तिरातः महाबलः महीध्रकस्य पुत्रः कीर्तिरातः कीर्त्या रातः रक्षितः इति तात्पर्यम् कीर्तिरातः विष्णुरातः विष्णुना रातः विष्णुरातः इति वयं कं वदामः परीक्षन् महाराजं विष्णुरातः इति वदामः एवं कीर्त्या रक्षितः कीर्तिरातः एषः कीर्तिरातस्य राजर्षेः महारोमा यजायत कीर्तिरातस्य पुत्रः महारोमा बहुरोमाणि तस्य शरीरे सन्ति महारोम्णस्तु धर्मात्मा स्वर्णरोमा व्यजायत महारोम्णस्य रोम्णः पुत्रः स्वर्णरोमा तस्य रोमाणि सर्वाणि सुवर्णमयानि अभवन् स्वर्णरोम्णस्तु राजर्षेः ह्रस्वरोमा व्यजायत स्वर्णरोमणः पुत्रः ह्रस्वरोमा अभवत् तस्य बहु अल्पानि रोमाणि जातानि तस्य पुत्रद्वयं राज्ञः धर्मज्ञस्य महात्मनः तस्य पुत्रद्वयं ज्येष्ठोऽहम् अनुजो भ्राता मम वीर कुशध्वजः मम भ्राता कुशध्वजः एषः अहं जनकः ज्येष्ठः अहं मां क्षीरध्वजमिति वदन्ति मां तु ज्येष्ठं पिता राजा सोऽभिषिच्य पिता मम मां ज्येष्ठं क्षीरध्वजम् अभिषिच्य मम पिता कुशध्वजं समावेश्य भारं मयि वनङ्गतः कुशध्वजं मम उपरि समर्प्य भवान् रक्षतु रे इत्युक्त्वा सः अरण्यं गतवान् वृद्धे पितरि स्वर्याते धर्मेण धुरमावहम् अहमेव धर्मानुसारं धुरं राज्यभारम् अहं पालितवान् स्वीकृतवान् भ्रातरं देव संकाशं स्नेहात् पश्यन् कुशध्वजम् एतं सोदरमहं स्नेहेन पश्यामि कस्यचित् त्वथ कालस्य साङ्काश्यादागतः पुरात् सुधन्वा वीर्यवान् राजा मिथिलामवरोधकः सुधन्वा इति एकः साङ्काश्यपुरीतः आगतः महाराजः सः अस्माकं पुरीं मिथिलाम् अवरुद्धवान् सैन्येन स च मे प्रेषयामास शैवं धनुरनुत्तमम् स च मे प्रेषयामास शैवं धनुरनुत्तमम्
शिवधनुः अत्र पुनः अन्य कथा वर्तते। सः शिवधनुः बलात्कारेण एतेषां सकाशादेव स्वीकृतवान् इति ज्ञातव्यम्। अत्र तद्धनुः पुनः महाबलेन महासैन्येन आगत्य शिवधनुः स्वाधीनं कृतवान्। शिवधनुः स्वाधीनं कृत्वा सः किमुक्तवान्? शैवं धनुः ददामि सीता कन्या दीयताम् इति उक्तवान्। सीता च कन्या पद्माक्षी मह्यं वै दीयतामिति। शिवधनुः अपहृत्य स्वीकृतवान्। स्वीकृत्य शैवधनुर्ददामि, सीतां मम कृते ददातु। तस्याः प्रसादात् महर्षे युद्धमासीन्मया सह। तस्य अप्रसादात्, तस्य सः अप्रसन्नः आसीत्, अतः अहं तेन सह युद्धं कृतवान्। अहमपि अप्रसन्नः तद्विषये। सः दुष्टः। सः तो अभिमुखो राजा सुधन्वा तु मया रणे। युद्धे मया सुधन्वा सह निहतः। निहत्य तं मुनिश्रेष्ठ सुधन्वानं नराधिपम्। अहं तं सुधन्वानं नराधिपं हतवान्। सांकाश्ये भ्रातरं शूरम् अभ्यषिञ्चं कुशध्वजम्। सांकाश्यपुरे मम सोदरं कुशध्वजं तत्र अहं स्थापितवान्। कनीयानेश मे भ्राता अहं ज्येष्ठो महामुने। अहं ज्येष्ठः, एषः कनीयान् मम सोदरः एषः। ददामि परमप्रीतः वध्वौ ते मुनिपुङ्गवा। अहं मम पुत्रीं ददामि, मम पुत्रीम् एवं सीतां रामाय भद्रन्ते ऊर्मिलां लक्ष्मणाय वै। वीर्यशुल्कां मम सुतां सीतां सुरसुतोपमां। सुरसुतोपमां देवसुतावद्वर्तते मम पुत्री, देवस्त्री इव वर्तते। अतः वीर्यशुल्का, अतः तां वीर्यशुल्काम् अहम् इदानीं सीतां तव पुत्राय रामाय ददामि इति उक्तवान्। ऊर्मिलां लक्ष्मणाय ददामि। द्वितीयाम् ऊर्मिलां चैव त्रिर्वदामि न संशयः। त्रिवारं वक्तव्यम्, अतः अहं त्रिवारं वदामि इति उक्तवान्। सीतां ददामि, सीतां ददामि रामाय, सीतां रामाय। वदन्तु, जपं कुर्वन्तु त्रिवारं। सीतां ददामि रामाय, सीतां ददामि रामाय, सीतां ददामि रामाय। ऊर्मिलां लक्ष्मणाय ददामि, ऊर्मिलां लक्ष्मणाय ददामि, ऊर्मिलां लक्ष्मणाय ददामि। लक्ष्मणाय ददामि सीतां रामाय ददामि। ये उक्तवन्तः ते सर्वेपि जनकपक्षजनाः अभवन् इदानीं। ददामि परमप्रीतः वध्वौ ते मुनिपुङ्गवा। रामलक्ष्मणयोः राजन् गोदानं कारयस्व। अतः ददामि परमप्रीतः सन् अहं ददामि वध्वौ ते भविष्यतः एते मी कोडल्लु वीरु इति दर्शितवान्। रामलक्ष्मणयोः राजन् गोदानं कारयस्व। गोदानं कारय। पितृकार्यं च भद्रं ते ततो वैवाहिकं कुरु। पितृकार्यमपि कर्तव्यं। पितृकार्यं नाम नांदी श्राद्धम् इति वदन्ति। పెళ్లి పత్రికలు కూడా చేస్తున్నట్టున్నారు రాజేశ్వరి మాత గారు। అతః किमपि दर्शयति పెళ్లి పత్రికా वा किम्? अतः पितृकार्यं च कर्तव्यं, नांदी श्राद्धादिकं कर्तव्यं। तदनन्तरं वैवाहिकं कुरु। मघाह्यद्य महाबाहो तृतीय दिवसे प्रभो। अद्य मघा नक्षत्रम् अस्ति। तृतीय दिवसे मघा अस्ति। मघा उब्बा इत्युक्ते पूफा। पूफा इत्युक्ते पूर्व फल्गुनी। फल्गुन्याम् उत्तरे उत्तर फल्गुनी अनन्तरं तस्मिन् वैवाहिकं कुरु। उत्तर फल्गुन्यां वैवाहिकं कुरु। रामलक्ष्मणयोरर्थे कार्यं रामलक्ष्मणयोरर्थे दानं कार्यं सुखोदयम्। परश्वः इति उक्तं। परश्वः न श्वः एव।
उत्तरफल्गुनी नक्षत्रं श्वः वर्तते। अतः रामलक्ष्मणयोरर्थे दानं कार्यं सुखोदयं। रामलक्ष्मणयोः कृते एतत् कार्यं कर्तव्यं। किं किं दानादिकं कर्तव्यं तत् सर्वमपि कारयन्तु। वयमपि कारयामः। शीघ्रं सिद्धाः भवन्तु। श्वः पेळ्ळि व्यवस्थां कुर्वन्तु। सर्वेपि श्वः सीतारामयोः अस्माकमपि भवतां समीपे रामलक्ष्मणौ स्तः चेत् राम सीतारामौ भवेतां चेत् सीतारामौ उर्मिला लक्ष्मणौ योजयतम्। एवं भरत माण्डवी भरतौ एवं अपि च तयोः निर्णयः न जातः। इदमिदानीमेव आगतः इति कृत्वा कुशध्वजस्य यदेन सह भाषणं न कृतवान्। करिष्यति, मनसि वर्तते भावः। ओम तत्स इत्यर्थ श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 71तमः सर्गः। समुक्तवन्तं वैदेहं विश्वामित्रो महामुनिः उवाच वचनं वीरं वसिष्ठसहितो नृपं। विश्वामित्र महर्षिः एतत् प्रस्तावं करिष्यति श्वः। करिष्यति, सद्यः विवाहमपि करिष्यामः श्वः। अतः सर्वेपि मधुर पदार्थान् अपि कुर्वन्तु। आगतेभ्यः अतिथिभ्यः आतिथ्यं सम्यक् कर्तव्यं। क्षीरं दधि घृतम्। अत्र श्वः एकादशी इति कृत्वा उपवासः इति न चिन्तयन्तु। यथा सम्प्रदायम् उपवासं चेत् उपवासं कुर्वन्तु। एकम् उपवासानुकूलप्रसादं कुर्वन्तु। एकं प्रसादं भोजनानुकूल बालकानां भोजनानुकूल प्रसादं कुर्वन्तु। उभयमपि ये भोजनं कुर्वन्ति ते उपवास प्रसादमपि कुर्वन्ति, खादन्ति। अतः सर्वेपि सम्यक् मधुर पदार्थान् तैल पक्व पदार्थान् कुर्वन्तु। कुर्मः। श्वः अर्पयामः। हरिः ओम्। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। अत्र श्लोकाः वक्तव्याः इति वदति। प्रथमश्लोकः, द्वितीयश्लोकः, तृतीयश्लोकः, चतुर्थश्लोकः, पंचमश्लोकः, षष्ठश्लोकः, सप्तमः अष्टमश्च, नवमश्लोकः, एकादशश्लोकः, त्रयोदशश्लोकः, पंचदशश्लोकः, षोडशश्लोकः, सप्तदशश्लोकः, अष्टादशश्लोकः, नवदशश्लोकः, त्रिचत्वारिंशत्, चतुश्चत्वारिंशत्, पंचश्लोकाः। अनन्तरं महोदय 19 श्लोकः, प्रथमश्लोकः, द्वितीयश्लोकः, तृतीयश्लोकः, क्षम्यतां महोदय। चतुर्थश्लोकः। महोदय 19 श्लोक अनन्तरं श्लोक पुनरेकवारं वदतु। किमनन्तरम्? 19 श्लोकः महोदय। 19 श्लोकः अनन्तरं। 19 श्लोकानन्तरं
साक्षात् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् आं महोदय मध्ये सर्वं खादामः। वक्तुं शक्यते, सर्वं वक्तव्यं भवति। अतः अनन्तरं 170तमे सर्गे प्रथमश्लोकः, द्वितीयश्लोकः, तृतीयश्लोकः, चतुर्थश्लोकः, पञ्चमश्लोकः, चतुर्थश्लोकपर्यन्तम्। अनन्तरं त्रयोदशश्लोक द्वितीयभागः, चतुर्दशश्लोकः, पञ्चदशश्लोकः, षोडशश्लोकः, सप्तदशश्लोकः, अष्टादशश्लोकः, नवदशश्लोकः, विंशतिश्लोकः, एकविंशतिश्लोकः, चतुर्विंशश्लोकः, ओम स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु, पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु, जीवन्तु शरदां शतम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा तयाति ब्रह्मणस्थानं। ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तस्यै भवतु मङ्गलम्। यन्मङ्गलं सुपर्णस्य विनता कल्पयत् पुरा अमृतं प्रार्थयानस्य दत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यान् घनतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। दीनविक्रमान् प्रक्रमतो विष्णोरमित तेजसः यदासीन् मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋषयः सागराद्वीपा वेदा लोकादिशश्चते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम्। वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम्। हरि ओम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत् तत्। हरि ओम्। केऽपि सन्देहाः सन्ति वा? मया अभवत् मम सन्देहः मयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः महोदय। श्वः मिलामः।